ओम श्री भैरवाय नमः। अथ बटुक भैरव स्तोत्रम्। ध्यानम्। ओम करकलित कपालः कुंडली दंडपाणिस्तरुणतिमिरनील ब्यालयज्ञोपवीतिः क्रतुर समय सपरिहार विघ्न विच्छेद हेतुर जयति बटुकनाथः सिद्धिदः साधकानां। स्तोत्रम्। ओम भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मानसांसी खरपरासी स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः कंकालः कामसमनः कलाकाष्ठातनो कवि त्रिनेत्रो बहुनेत्रस्य तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभावान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो जलन्नेत्र त्रिशिखी च त्रिलोकभृत् त्रिवृत्ततनयोडिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुंडी च नागयज्ञोपवीतवान् जृम्भणो मोहनस्तम्भीर्मारणः चोबणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिकान्तः कामिनीवसकृद्वसिः जगद्रक्षाकरो नन्तो मायामन्त्रोषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीवहि। ओम श्री भैरवाय नमः।